सर्वेभ्यो नमो नमः। देववाणी संस्कृतम् ई गुरुकुलम् यूट्यूब चलदृश्यं प्रति भवतां सर्वेषां हार्दिकं स्वागतम्। मित्राणि, अद्यतः वयम् एकां नूतनां श्रृङ्खलाम् आरब्धुं गच्छामः। तस्याः श्रृङ्खलायाः नाम वर्तते गीतानां गायनम्। अस्यां श्रृङ्खलायां संस्कृतस्य गीतानि भविष्यन्ति। अस्तु, आगच्छन्तु, एकां गीतिकाम् अद्य गास्यामः। अस्याः गीतिकायाः नाम वर्तते अहं प्रभाते उत्तिष्ठामि। अहं प्रातःकाले प्रतिदिनम् उत्तिष्ठामि, न तु मध्याह्नकाले इति मनसि विचिन्त्य भावान् अत्र प्रकटीकरिष्यामः। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। देवान् भक्तवरेण्यन्नत्वा पठने मतिं विधास्यामि। देवान् भक्तवरेण्यन्नत्वा पठने मतिं विधास्यामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। तारस्वरेण भवन्तः अपि गायनं कुर्वन्तु। भवतां ध्वनिः मम कर्णयोः आगत्य पतेत् इति। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। विना विलम्बं शालां गच्छन् पाठ्यांशान् अवगच्छामि। विना विलम्बं शालां गच्छन् पाठ्यांशान् अवगच्छामि। सर्वान् विषयान् सम्यगधीत्य बुद्धिविशदतां प्राप्नोमि। सर्वान् विषयान् सम्यगधीत्य बुद्धिविशदतां प्राप्नोमि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। शिष्टाचारान् साधुविचारान् वृद्धिकरान् आकलयामि। शिष्टाचारान् साधुविचारान् वृद्धिकरान् आकलयामि। विद्याभ्यासाचारविचारैः सर्वश्रेष्ठतां विन्दामि। विद्याभ्यासाचारविचारैः सर्वश्रेष्ठतां विन्दामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि, मातापितरौ प्रणमामि।
माता पितरौ प्रणमामि। अस्याम गीतिकायाम बहुत्तमाः विचाराः प्रकटीकृताः सन्ति। इदानीं हिन्दीभाषायाम् अत्र न वक्ष्यामि, संस्कृतं संस्कृतेन एव पठनं पाठनं च भविष्यति, तदा तु संस्कृतभाषायाः प्रचारः भविष्यति। अन्यथा तु हिन्दीभाषायाः आङ्ग्लभाषायाः वा प्रचारः भविष्यति, परन्तु अस्माकम् उद्देश्यं तन्नास्ति खलु। अस्माकम् उद्देश्यम् अस्ति संसारस्य प्रत्येकं जनः संस्कृतवाणीं भाषमाणः भवेत्, ऋषिवाणीं भाषमाणः भवेत् इति अस्माकम् उद्देश्यं खलु। अस्य देववाणी संस्कृतम् ई गुरुकुलम् इत्यस्य यूट्यूब चलदृश्यस्य प्रामुख्येन एतत् उद्देश्यम् अस्ति खलु। गृहे गृहे, ग्रामे ग्रामे, नगरे नगरे, देशे देशे च सर्वे जनाः संस्कृतं सम्भाषमाणाः भवेयुः। अस्तु, अत्रैव एतां गीतिकां विरमामः। सर्वेभ्यो नमो नमः।